ओम श्री कृष्णाय परमात्मने नमः श्रीमद् भगवत् गीता अतद्वादशोऽध्यायः भक्ति योगः अर्जुन उवाच एवं सतत युक्ताये भक्तास्त्वं परियुपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः श्रीभगवानुवाच मय्या वेश्यमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमामताः ये त्वक्षरमनिर्देश्यम् अव्यक्तं परियुपासते उपासते सर्वत्र गमचिन्त्यञ्च कूटस्थमचलं ध्रुवं संनियम्ये सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ताहि गतिर्दुःखं देहवद्भिरवाक्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् न चिरात् पार्था मय्यावेशित चेतसां मय्येव मन आधत्वा मयि बुद्धिं निवेशय निवसिष्यसि मयि एव अथ ऊर्ध्वं न सञ्जयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय अभ्यासेभ्य समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि

एवजो निर्ममो निरहंकारः राम का रहा समा योगी केतात्मा दृढ़ निश्चय हा मायर पितामहो बुद्धि ही योग मध्यसमय क्रिया हा केशवानो मैं प्रिया हा अनपेक्ष्य शूटियर दक्षा हा उदासी नोगत अव्यथा हा सर्व परित्यागी यो मध्य कस्मे प्रिया हा यो न रुष्यती न वेष्टी न शोचती न कामचती शुभा शुभा परित्यागी भक्तिमान यस्मे प्रिया हा समस्त्रोच्चमित्रेच्छा तथा माना न सुखदुखे सु समसंग विवर्जितः कुलीयनेन्द्रस्तु देर्घो भवति संतुष्टो येन केन चित्त अनिकेतस्थिरमतिः भक्तिमान् मे प्रियन्नरः येदु धरण्यामृतम इदम् यथोक्तं परियुपासते स तथा भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः